ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे भवामः। अस्मिन् प्रकरणे तत्र गतपाठे सूत्रं पठितम् अस्माभिः, वाहनमाहितात् इति। आरोप्य यदुह्यते तद्वाचिस्थान्निमित्तात् परस्य वाहननकारस्य णत्वं भवति इति तस्य अर्थः दृष्टः। इक्षुवाहनम् इत्यादीनि उदाहरणानि साधितानि, इन्द्रवाहनम् इत्यादीनि प्रत्युदाहरणानि अपि चिन्तितानि। विशेषेण वाहन इति शब्दे वृद्धिविधानं नान्येन सूत्रेण केनापि सम्भवति इति कृत्वा अत्रैव निपातनात् अतुपधायाः इत्यनेन वृद्धिः अत्र अस्माभिः दृष्टा। तदनन्तरं सूत्रं पठितं पानं देशे इति। तस्य च अर्थः पूर्वपदस्थान्निमित्तात् परस्य पानस्य नस्य णत्वं स्यात् देशे गम्ये इति अर्थः पठितः। तत्र क्षीरपाणाः, सुरापाणाः इत्यादीनि उदाहरणानि साधितानि। ततः तत्र वार्तिकमेकं पठितं, गिरिनद्यादीनां वा गिरिनदी इति। तत्र विकल्पेन णत्वस्य उदाहरणं गिरिनद्यादिगणपठितानां शब्दानाम् अस्माभिः दृष्टं। चक्रनितम्बा चक्रनितम्बा इति उदाहरणान्तरं दृष्टं। तदनन्तरम् अस्माभिः सूत्रम् आरब्धं, प्रातिपदिकान्तनुं विभक्तिषु च इति। तस्य सूत्रस्य पूर्वपदस्थान्निमित्तात् परस्य एषु स्थितस्य नस्य णः वा स्यात् विकल्पेन स्यात् इति। तत्र विकल्पेन णत्वविवक्षा णत्वविधानं तत्र दृष्टं। तत्र प्रातिपदिकान्ते विद्यमानस्य नकारस्य णत्वं भवति इत्यत्र अस्माभिः उदाहरणं दृष्टं, माषवापिणौ इति। तत्र अणिनि प्रत्ययान्तत्वात् प्रातिपदिकस्य अन्ते नकारः लभ्यते, अतः तस्य पूर्वपदस्थान्निमित्तात् पूर्वपदस्थात् निमित्तत्वात् तस्य णकारः भवति, अतः माषवापिणौ इति रूपं साधितम्। तदनन्तरं नुमि विद्यमानस्य अथवा नुमः विद्यमानस्य नकारस्य णत्वं भवति इति एतदर्थं व्रीहिवापाणि इति नपुंसकलिङ्गे उदाहरणं साधितं। व्रीहिवापाणि कृषीवलकुलानि इति तत्र विशेषणं दत्तम्, अर्थात् नपुंसकलिङ्गे प्रथमाविभक्ते बहुवचने इदं रूपं भवति इति एतदर्थम्। इति प्रातिपदिकान्तस्य एकम् उदाहरणं, प्रातिपदिकान्ते विद्यमानस्य नस्य णत्वस्य एकम् उदाहरणं, नुमः च नस्य णत्वस्य एकम् उदाहरणम् अस्माभिः दृष्टम्। इदानीं तृतीयः विषयः वर्तते सूत्रे, विभक्तौ इति। नाम विभक्तौ विद्यमानस्य तत्र नकारस्यापि णत्वं भवति यदि पूर्वपदे किमपि तत्र निमित्तं भवति तर्हि। निमित्तञ्च निमित्तवर्णश्च र, ष अथवा ऋ वर्णः अपि नकारस्य स्थाने णत्वाय भवति इति वयं जानीमः। एवञ्च नवविंशः पाठः एषः अस्माकं गतपाठः सञ्जातः। अधुना त्रिंशे पाठे वयं प्रविशन्तः स्मः। त्रिंशे अस्मिन् पाठे तत्र
अग्रे विचारः क्रियते तदेव प्रातिपदिकान्तनुं विभक्तिषु इत्यस्मिन् सूत्रे तत्र प्रातिपदिकस्य यः नकारः तस्य णत्वस्य उदाहरणं व्याख्याता कथयति। माषवापेणेति अर्थात् मूले तत्र विभक्तौ इति उक्तं खलु, विभक्तौ माषवापेण इति। ततः अपि पूर्वं सत्यं विभक्तौ नाम उदाह्रियते इति शेषः इति, नाम विभक्तौ इदानीम् उदाहरणं ददामि इति मूले एतद् वक्तुं विभक्तौ इत्युक्तं। तदनन्तरं माषवापेण इति अग्रे उदाहरणं तु दत्तमेव अस्ति। तस्य सिद्धिः कर्तव्या। किं कथयति? तृतीया विभक्तिस्थत्वस्य किं कथयति? तृतीया विभक्तिस्थत्वात् नस्य णत्वम् इति। तर्हि माषवाप इति शब्दः खलु भवति, एवं खलु? माषवापशब्दश्च अस्माभिः तदेव माषाणां वापः इति वा तत्र विग्रहः कर्तव्यः, अथवा माषान् वपति एवं माषान् वपति इति माषवापः तदेव अणप्रत्ययं विधाय तत्र कर्मण्यण् यथा अस्माभिः व्रीहिवापाणि इत्यत्र कर्मण्यण् कृतः किल, तद्वत् अत्रापि सत्यं पुल्लिङ्गे इदं रूपम् इत्येव विशेषः। माषवापाणि इति तु नपुंसकलिङ्गे इति वयं जानीमः। अतः अत्र माषवापशब्दात् टा प्रत्ययः, टा इत्यस्य स्थाने टाङसिङसामिनात्स्याः इत्यनेन इनादेशः भवति रामेण इत्यत्र यथा। अतः माषवाप इन इत्यवस्थायां तत्र प्रातिपदिकान्तनुं विभक्तिषु इत्यनेन सूत्रेण नकारस्य णत्वं भवति। अतः माषवाप इन गुणः माषवापेन णत्वानन्तरं माषवापेण इति रूपं सिद्धं भवति। अट्कुवाङ्नं व्यवायेपि इत्यनेन तु अत्र णत्वं न प्राप्तं भवति स्म, यतः तेन तु समानपदे नाम अखण्डपदे एव णत्वम् उच्यते। अत्र तु अखण्डपदं नास्ति, अत्र तु पदद्वयं भवति इति कृत्वा णत्वम् अत्र तेन न भवति। अतः अस्य सूत्रस्य तत्र प्रयोजनं भवति इत्यर्थः। अस्तु, तर्हि अग्रे किं कथयति? इत्यादीति नाम मूले उक्तं किं? पक्षे माषवापिनौ इत्यादि व्याख्याता कथयति। नाम णत्वाभावपक्षे यत्र णत्वं न भवति तस्मिन् पक्षे माषवापिनौ माषवापानि माषवापेन इत्युदाहार्यम् इति भावः। नाम इमानि उदाहरणानि णत्वाभावपक्षे ज्ञातव्यानि इत्यर्थः। यतः प्रातिपदिकान्तनुं विभक्तिषु च इत्यनेन विकल्पेन खलु उच्यते किं णत्वविधानम् एवं किल। अस्तु, इदानीम् अग्रे वयम् अग्रिमं विचारं प्रति प्रविशामः। अग्रे अस्ति कश्चन विशिष्टः विचारः। तदर्थम् अवतरणिकाम् उपस्थापयति, अवतरणिकामाध्यमेन अस्मान् प्रवेशयति व्याख्याता। पश्यन्तु, ननु गर्गाणां भगिनी गर्गभगिनी इत्यत्र ङीप् प्रत्ययप्रकृतिभूतभगिन् शब्दात्मकप्रातिपदिकान्तत्वात् नकारस्य णत्वविकल्पः कुतः न स्यात् इत्यत आह। समीचीनम्।
न, एषा अवतरणिका सम्यक्तया आदौ अवगन्तव्या। तदनन्तरम् अग्रे ग्रन्थकारेण किं वक्तुम् इष्यते तद् अस्माकं स्पष्टं भविष्यति खलु। उच्यते गर्गभगिनी इति कश्चन प्रयोगः वर्तते। तत्र अन्ते कः प्रत्ययः दृश्यते? ई इति प्रत्ययः दृश्यते, एवं किल। गर्गभगिनी इत्यत्र किं कथयति? ङी प्रत्ययप्रकृतिभूतः अस्ति अत्र भगिन् शब्दः। भगः अस्याः अस्ति इत्यस्मिन् अर्थे, अथवा भगः अस्य वर्तते इत्यस्मिन् अर्थे, ऐश्वर्यादि अर्थेषु यः भगशब्दः उपयुज्यते विभिन्नेषु अर्थेषु च वर्तते। अतः भगं वा भगः वा अस्याः वर्तते इत्यस्मिन् अर्थे भगशब्दात् तत्र अत इनि ठनौ इत्यनेन इनि प्रत्ययः क्रियते। भग इन् इनि इत्यस्य इकारः तत्र न तिष्ठति, गच्छति, इन् इत्येव अवशिष्यते। भग इन् गकारोत्तरवर्ती यः अकारः तस्य लोपः भवति भग इन्। भगिन् इति भगिन् इत्यस्मात् ङीप् प्रत्ययः तत्र भवति। स च ङीप् तच्च ङीप् प्रत्ययविधानम् अस्माभिः पूर्वं पठितमेव। तत्र नान्तत्वात् ङीप् प्रत्ययः भवति इति स्त्रीलिङ्ग प्रकरणे अस्माभिः पठितमेव। नकारान्तात् ङीपः विधानम् इति। अस्तु, ऋण्नेभ्यो ङीप् इत्यनेन। अस्तु, तर्हि गर्गभगिन् ई गर्गभगिनी वस्तुतः गर्गाणां भगिनी इति विग्रहस्य प्रदर्शनादपि पूर्वं भगिनी इति शब्दः स्वातन्त्र्येण पृथक् निर्मीयते। गर्गाणां भगः इति समासं कृत्वा तदनन्तरं तत्र इनि प्रत्ययः, तदनन्तरं तत्र स्त्रीलिङ्गप्रत्ययः इति क्रमः नास्ति। क्रमः तु स्वतन्त्रः भगिनीशब्दः स्वीक्रियते, तस्य सः भगिनीशब्दः षष्ठ्यन्तेन अथवा षष्ठ्यन्तं यत् पदं वर्तते गर्गाणां तस्य भगिनी इति प्रथमान्तेन समासः भवति। एवं खलु। अतः किं कथयति अत्र? ङी प्रत्ययप्रकृतिभूतभगिन् शब्दात्मकप्रातिपदिकान्तत्वात् इति। तर्हि प्रकृते अपि ङीप् प्रत्ययस्य प्रकृतिः का अस्ति? गर्गभगिन् इति कथयति। गर्गभगिन् इति तत्र मूलप्रातिपदिकम्, एवं खलु। तस्य अन्ते नकारः लब्धः खलु। यथा प्रातिपदिकान्ते माषवापिणौ इत्यत्र दृष्टम् अस्माभिः। माषवापिन् इत्यस्मात् औ इति प्रत्ययः, अतः तत्र विद्यमानस्य नकारस्य विकल्पेन णत्वं कृतम्। एवम् अत्रापि ङीप् प्रत्ययस्य प्रकृतिभूतः यः शब्दः वर्तते भगिन् इति, तत्र अथवा यत् प्रातिपदिकं वर्तते तस्य प्रातिपदिकस्य अन्ते न इति वर्णः लब्धः खलु। अतः तत्र नकारस्य णत्वविकल्पः कुतः न स्यात्? कुतः नाम प्रातिपदिकस्य अन्ते अत्र न वर्णः लभ्यमानः अस्ति एव। अतः अत्र अस्य नकारस्य णत्वं कुतः न स्यात्? गर्गभगिनी इत्यपि एकं रूपं कुतः न भवति? गर्गभगिनी इत्येव कुतः उच्यते? यतः पूर्वपदे रेफः निमित्तरूपः निमित्तभूतः अस्ति एव। इत्यत आह किम् आह? तत्र वार्तिकं वर्तते। किं वर्तते? उत्तरपदं यत्प्रातिपदिकं तदन्तस्यैव णत्वम् इति। नाम उत्तरपदमिति प्रथमान्तं पदं भवति, यत् इति प्रथमान्तं भवति यदिति शब्दस्य, प्रातिपदिकम् इत्यपि प्रथमान्तं भवति, तदन्तस्य एव णत्वम्। एवं किल। सः अन्ते यस्य तदन्तं तस्य तदन्तस्य एव इति अव्ययपदम् णत्वम् इति तत्र विधीयमानं प्रथमान्तम्। एवं खलु। अस्य वार्तिकस्य अर्थं कथयन्
कथयति व्याख्याता पूर्वपदेन अस्य अर्थः अवधानेन अवगन्तव्यः पूर्वपदेन उत्तरपदम् आक्षिप्तं नाम उत्तरपदं कुतः लब्धं नाम सूत्रे एव विशिष्टा व्यवस्था एतेन वार्तिकेन उच्यमाना अस्ति इत्यर्थः सूत्रे च पूर्वपदात् संज्ञायामगः इत्यस्मात् पूर्वपदात् इति आगच्छति खलु अतः पूर्वपदात् इति कथनेन एव उत्तरपदस्य प्राप्तिः भवति आक्षेपात् पूर्वपदं यदि अस्ति इति केनापि उच्यते तर्हि उत्तरपदमपि अस्ति एव इत्यर्थः एवं किल तर्हि किं कथयति पूर्वपदेन उत्तरपदम् आक्षिप्तं समीचीनं तच्च प्रातिपदिकस्य एव विशेषणम् उत्तरपदं यद् वर्तते तत् प्रातिपदिकस्य एव विशेषणं भवति उत्तरपदमत्र प्रातिपदिकरूपं ग्राह्यम् इत्यर्थः न तु तदन्तस्य उत्तरपदं यदा आक्षिप्यते तद् प्रातिपदिकस्यैव विशेषणं भवति परन्तु तदन्तस्य विशेषणं न भवति एवं किल उदाहरणे स्पष्टीभविष्यति नापि नुं विभक्त्योः नाम प्रातिपदिकं यद् वर्तते तद् नाम प्रातिपदिकम् इति इत्यस्य कृते उत्तरपदमिति यद् विशेषणं दीयते नाम पूर्वपदेन उत्तरपदम् आक्षिप्तम् इति नाम आक्षेपात् उत्तरपदम् इति अर्थः यः लभ्यते सूत्रे एव तदुत्तरपदं प्रातिपदिकस्य एव विशेषणं भवति न तु तदन्तस्य एवं किल तदन्तशब्देन अत्र कः ग्राह्यः इति स्पष्टीभविष्यति उदाहरणे अतः अपि च कथयति नापि नुं विभक्त्योः नाम नुमः अपि विशेषणं तन्न भवति अपि च विभक्तेः अपि विशेषणं तन्न भवति एवं किल नाम तत्र उत्तरपदं यद् वर्तते तत् प्रातिपदिकान्तं भवेत् किमुक्तवान् पूर्वपदेन उत्तरपदम् आक्षिप्तं तच्च प्रातिपदिकस्य एव विशेषणं न तु तदन्तस्य एवं किल नापि नुं विभक्त्योः नाम नुमः अपि विशेषणं नास्ति तत् किम् उत्तरपदम् असम्भवात् नाम कुतः नाम नुं केवलः नुम् उत्तरपदत्वेन परिगणयितुं न शक्यते केवला च विभक्तिरपि उत्तरपदत्वेन परिगणयितुं न शक्यते एवं किल तर्हि उत्तरपदं यद् अपेक्षितम् अस्माकं कृते तद् उत्तरपदं प्रातिपदिकान्तं तत्र नाम अपेक्षितं न तु तदन्तस्य इति यदुक्तं तस्य उदाहरणे वयं स्पष्टीकरणं करिष्यामः अतः कथयति अग्रे एवं रीत्या वार्तिकस्य अर्थम् उक्त्वा कथयति वयं सत्यामपेक्षायां पुनः उदाहरणे अपि वार्तिकस्य अर्थस्य चिन्तनं करिष्यामः अथवा उदाहरणविवरणवेलायामेव स्पष्टीभविष्यति इतोपि तत्र अग्रे उच्यते नेहेति मूले उक्तं नेह गर्गाणां भगिनी गर्गभगिनी इति उक्तं खलु किं कथयति गर्गाणां भगिनी गर्गभगिनी इति षष्ठीसमासे भगिनी शब्दः उत्तरपदम् एवं किल उत्तरपदं किं वर्तते भगिनी इति शब्दः तत्र अस्माभिः भगिन् इति शब्देन सह समासः न क्रियते परन्तु भगिनी इति यः शब्दः वर्तते तेन सह समासः वर्तते भगिनी एव अत्र उत्तरपदत्वमपि भजते न तु प्रातिपदिकं नाम तत् प्रातिपदिकं नास्ति
कुतः? प्रत्ययान्तत्वात्। प्रत्ययान्तत्वं कुतः? यतः तत्र सुब्लुक् भवति खलु। गर्गाणां भगिनी इति लौकिकविग्रहः, गर्ग आं भगिनीसु इति अलौकिकविग्रहः। तदनन्तरं षष्ठी इति समासः, प्रातिपदिकसंज्ञा सुब्लुक्। ततः गर्गभगिनी इति लभ्यते। तर्हि सुप् यः लुप्तः सः तत्र नाम प्रत्ययलक्षणत्वेन वर्तते। अतः भगिनी शब्दः अत्र प्रातिपदिकं नास्ति। भगिनीशब्दः उत्तरपदत्वं भजते अत्र। अतः अत्र किं कर्तव्यं नाम नाम प्रातिपदिकविषये नाम प्रातिपदिकान्तम् इति यदुक्तं खलु सूत्रे, प्रातिपदिकान्तनुं विभक्तिषु इति यदुक्तं, तत्र उत्तरपदं यद्वर्तते तद् नाम यत् प्रातिपदिकं यद्वर्तते तस्य पदत्वम् अपि स्यात् अथवा उत्तरपदत्वम् अपि स्यात्। तस्य उत्तरपदत्वे सत्येव तत्र नाम तादृशप्रातिपदिकभूतस्य उत्तरपदत्वे सत्येव तत्र नकारस्य णत्वं भवति इति। नाम प्रातिपदिकम् इत्यस्य कृते उत्तरपदमिति विशेषणं दातव्यम् इत्यर्थः। एवं किल। एवं तर्हि गर्गभगिनी इत्यत्र भगिनीशब्दः यः वर्तते तत् प्रातिपदिकं नास्ति, तत्तु उत्तरपदं वर्तते। नाम केवलं प्रातिपदिकत्वं तस्य नास्ति, तस्य उत्तरपदत्वम् अपि अस्ति इति। अस्माकं कृते उत्तरपदत्वमपि अपेक्षितम् इति। कुतः? प्रत्ययान्तत्वात्। तत्र प्रत्ययः अन्ते अस्ति इति कृत्वा। अग्रे उच्यते लिङ्गविशिष्टपरिभाषया प्रातिपदिकग्रहणेन भगिनीशब्दस्य ग्रहणे अपि तदन्तम् ईकारः एव। परिभाषा पठिता खलु अस्माभिः का? प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति। अतः तया परिभाषया प्रातिपदिकग्रहणे नाम प्रातिपदिकस्य ग्रहणे सति लिङ्गविशिष्टस्यापि ग्रहणं भवति। तर्हि भगिनीशब्दः यः वर्तते तस्य भगिनीशब्दस्य ग्रहणे अपि तदन्तम् ईकारः एव भवति, न तु नकारः। अन्ते ईकारः लभ्यते, नकारः न लभ्यते। एवं खलु। अतः अस्य नाम उत्तरपदत्वेन लब्धस्य भगिनी इति प्रातिपदिकस्य तत्र नकारस्य णकारः न भवति। कुतः? यतः अस्य प्रातिपदिकस्य अन्ते नास्ति। अतः एव कथयति अग्रे अतो नतस्य इत्त्वं नतस्य इदं पाक्षिकं णत्वम् इति भावः। नाम णत्वमेव न भवति इति। एवं खलु। अतः तत्र वार्तिकेन यदुक्तं किम्? उत्तरपदं यत्प्रातिपदिकं तदन्तस्य एव ग्रहणम् इति। नाम उत्तरपदम् अत्र यत् प्रातिपदिकं नाम तद् उत्तरपदं यद्वर्तते, भवन्तः यदि व्याख्यायां किञ्चित् भ्रमं प्राप्नुवन्ति तर्हि मूले वार्तिके अवधानं कुर्वन्तु सर्वं पठित्वा। किम्? उत्तरपदं यत् प्रातिपदिकं वर्तते नाम उत्तरपदे नाम अत्र प्रातिपदिकान्तम् इत्यनेन प्रातिपदिकान्ते किं ग्राह्यं नाम प्रातिपदिकान्तशब्देन किं ग्राह्यं नाम तत् प्रातिपदिकम् उत्तरपदत्वेनपि अस्माकं सविधे स्यात् इति। एवं खलु। यथा अस्माभिः दृष्टमेव किं प्रातिपदिकान्त इत्यस्य उदाहरणं साधितं किं माषवापिणौ। एवं खलु। तत्र यदि वापिन् इत्यस्य सद्यः भवतां संशयः अस्ति यत् वापिन् इति नाम माष इति पूर्वपदं वापिन् इति उत्तरपदं तर्हि वापिन् इति यत् प्रातिपदिकम् अस्ति यत् किं तस्य तत्र उत्तरपदत्वमपि अस्ति वा अथवा न, एतस्मिन् विषये यदि सद्यः भ्रमः अस्ति तर्हि व्याख्यात्रा अग्रे वक्ष्यते। एवं खलु। व्याख्यात्रा अस्य समाधानम् अग्रे वक्ष्यते।
सद्यः तत्र एवं स्थापयन्तु यत् माषवापिणौ इत्यत्र मूलप्रातिपदिकं यस्मात् अस्माभिः औ प्रत्ययः कृतः माषवापिन् इति नकारान्तता या वर्तते तत्र वापिन् इत्यस्य उत्तरपदत्वम् अस्ति एव। परन्तु तस्य उत्तरपदत्वे यदि कश्चन संशयः भवतां स्यात् तर्हि तद् वक्ष्यते, अग्रे स्पष्टीकरिष्यते तत्र। अतः तत्र यदि सद्यः संशयः अस्ति तत् संशयं बुद्धौ स्थापयन्तु, निवृत्तिः भविष्यति। तर्हि अत्र तु सद्यः वार्तिकेन यदुक्तं नाम उत्तरपदं यद्वर्तते तद् प्रातिपदिकं नाम उत्तरपदं यत् प्रातिपदिकं तदन्तस्यैव णत्वं भवति। अत्र प्रातिपदिकान्तत्वेन यः विषयः अस्माभिः उच्यमानः वर्तते, प्रातिपदिकस्य अन्ते नकारः भवतु, तस्य उत्तरपदत्वम् अपि अपेक्षितं भवति इति अस्ति अपेक्षा। गर्गाणां भगिनी इत्यत्र उत्तरपदं भगिन् इति नास्ति, भगिनी इति उत्तरपदत्वं वर्तते। भगिन् इति प्रातिपदिकम् अस्ति, परन्तु अत्र समासप्रसङ्गे तत्प्रातिपदिकं न स्वीकृतं वर्तते, अथवा तद् उत्तरपदत्वेनापि न स्वीकृतं वर्तते। अत्र तु उत्तरपदत्वेन भगिनी इति शब्दः स्वीकृतः वर्तते। यश्च शब्दः समासे कर्तव्ये पुनः प्रातिपदिकत्वं गृह्णाति, एवं वा न वा? अतः एव वयं पुनः तत्र सुप्रत्ययं कुर्मः। हल्ङ्यादिना तस्य लोपः भवति। यद्यपि समस्तपदत्वे तु तस्य नाम समग्रस्य समासपदस्य प्रातिपदिकत्वं भवति यदा सर्वान्ते वयं प्रत्युत्पत्तिं कुर्मः। परन्तु प्रकृते अपि अस्माकम् अलौकिकविग्रहवेलायां भगिनीति शब्दः यः वर्तते सः प्रातिपदिकत्वेनापि गृहीतः खलु, तस्मादेव सुप्रत्ययः अपि कृतः। अतः सुप्रत्ययस्य प्रत्ययलक्षणत्वेन तस्य पदत्वम् अपि अस्ति, प्रातिपदिकत्वम् अपि अस्ति एव। अतः वार्तिकेन नियमः क्रियते, नाम उत्तरपदं यत् प्रातिपदिकं तस्य अन्ते यदि नकारः लभ्यते तस्य एव णत्वं भवतु, नान्यस्य। गर्गाणां भगिनी इत्यत्र तु भगिनी इति उत्तरपदत्वेन विद्यमानं यत् प्रातिपदिकं वर्तते तस्य तु अन्ते नकारः नास्ति, तस्य तु अन्ते ईकारः वर्तते। अतः तत्र विद्यमानस्य नकारस्य णत्वं न भवति इत्युच्यते इति अभिप्रायः एतावतः प्रतिपादनस्य। एवं खलु? अग्रे उच्यते नाम प्रातिपदिकस्य उत्तरपदविशेषणं सूत्रकारस्य सम्मतं, नाम वार्तिकेन तु तत्र स्पष्टतार्थम् उक्तं, नाम उत्तरपदं यत् प्रातिपदिकं तदन्तस्यैव णत्वं भवति इति। नाम तत् प्रातिपदिकं तस्य प्रातिपदिकस्य उत्तरपदत्वमपि स्यात् इत्यर्थः इति यदुक्तं वार्तिकेन तत् सूत्रकारस्यापि सम्मतं वर्तते इति। अपि न, परन्तु सूत्रकारस्य सम्मतमेव अस्ति इति। कथं सम्मतं वर्तते तद् उच्यते। किम्? अत एवेति मूले पश्यन्तु। इतः अग्रिमः विचारः स्पष्टीभविष्यति कदा? यदि एतावत्पर्यन्तम् अस्माभिः वार्तिकस्य प्रयोजनम् उदाहरणे च तस्य सङ्गतिः सम्यक्तया अवगता तर्हि समीचीनम्। अतः तद् नाम वार्तिकस्य अर्थः उदाहरणे च सङ्गतिं वयं स्पष्टतया बुद्धौ स्थापयेम। भवतु किमाह अत एव नुङ्ग्रहणं कृतम् इति उच्यते। नाम नुङ्ग्रहणम् अतः एव कृतं। किमर्थं कृतं? यत् तत्र प्रातिपदिकं यद् उत्तरपदं इत्यस्य सिद्धान्तस्य ध्वनिः उत्तिष्ठेत्, तदर्थम् एव तत्र नुङ्ग्रहणं कृतं। कथं? नाम नुङ्ग्रहणेन
कथमिदं ज्ञायते यत् यत् प्रातिपदिकं वर्तते पूर्वपदस्थात् परतः यत् प्रातिपदिकं वर्तते तद् उत्तरपदमपि भवतु इत्यत्र नुं ग्रहणं कथं कारणं भवति कथयति अग्रे व्याख्यातारं पश्यन्तु। प्रातिपदिकस्य उत्तरपदविशेषणादेव उत्तरपदत्वविशेषणादेव सूत्रकारेण कृतं नुं ग्रहणम् अर्थवत् इति। अतः एव तस्य तत्र प्रयोजनं भवति, अतः एव नुं ग्रहणम् अर्थवत् भवति, अन्यथा तदनर्थकम् इत्यर्थः। अन्यथा नुं ग्रहणम् अनर्थकं भवति यदि प्रातिपदिकस्य उत्तरपदविशेषणत्वं वयं नाङ्गीकुर्मः, नाम प्रातिपदिकम् उत्तरपदमपि भवतु इति यदि सिद्धान्तः नोच्येत तर्हि नुं ग्रहणम् अनर्थकं भवति। प्रातिपदिकस्य उत्तरपदविशेषणत्वे सत्येव नुं ग्रहणस्य अत्र चारितार्थ्यम् अथवा अर्थवत्वं भवति इत्यर्थः। कुतः कथं तत्प्रतिपादनीयं खलु। अतः कथयति कुतः इत्यत आह किमाह अङ्गस्य उपरि पश्यन्तु मूले अङ्गस्य नुं विधानात् तद्भक्तो हि नुं न तु उत्तरपदस्य। तत्र परिभाषाप्रकरणे मिदचोन्त्यात् परः इति सूत्रपठनवेलायां व्याख्याता तत्र नुं यस्य उक्तः भवति तस्य एव अवयवः भवति इति प्रतिपादयन्, नाम मित् यस्य भवति तस्य एव तत्र विषयस्य प्रतिपादनं कुर्वन् तत्र कथयति किं वस्तुतस्तु यस्य समुदायस्य मिद्विहितः तस्य अचां मध्ये यो अन्त्यः तस्मात् परः तस्य समुदायस्य अन्तावयवः इति व्याख्येयम्। अतः एव समुदायभक्तो मित्, भक्तः नाम तत्र अवयवः इत्यर्थः इति भाष्यं सङ्गच्छते। समासाश्रयविधौ मूलकारश्च वक्ष्यति इति तत्र कथयन्नस्ति। यदि भवन्तः मितुजोन्त्यात् परः इत्यत्र बालमनोरमां पश्यन्ति तत्र कथयति किं समासाश्रयविधौ मूलकारश्च वक्ष्यति किम् अङ्गस्य नुं विधानात् तद्भक्तो हि नुम्। अतः तत्र विद्यमाना पङ्क्तिः अधुना भवतां स्पष्टा भविष्यति यदि भवन्तः तदारभ्य बालमनोरमा व्याख्यानसहितं विषयं पठन्तः सन्ति। तत्र बालमनोरमाकारेण उक्तं समासाश्रयविधिप्रकरणे भवन्तः ज्ञास्यन्ति यत् अङ्गस्य नुं विधानात् तद्भक्तो हि नुं, नाम अङ्गस्य नुं विहितः अतः तद्भक्तः नाम तस्य एव अवयवरूपः भवति। कः नुम्। अस्तु, प्रकृतमनुसरामः। तत्र विषयः आरब्धः आसीत्, नाम तद् व्याख्यात्रा एवम् उक्तम् आसीत् यद् अग्रे वक्ष्यति इति कृत्वा भवतां श्रोतॄणां कृते अपि कश्चन अयं विचारः अत्र स्मारितः मया। अधिकजिज्ञासायै तु तत्रत्यं विचारम् अवगत्य अत्र पुनः चिन्तनं कुर्वन्ति यदि तर्हि तत्रत्यः विचारः पूर्णतया स्पष्टः भविष्यति। अयमेव च शास्त्रपौर्वापर्यसम्बन्धः। अस्तु, कुत इत्यतः अङ्गस्येति मूले किमुक्तम् अङ्गस्य नुं विधानात् तद्भक्तो हि नुं। भक्तः नाम अवयवः, अङ्गस्य नुं विहितः एवं किल। अतः अङ्गस्य नुं विधानात् तस्य भक्तः नाम अवयवः भवति। कः नुम् इत्यर्थः। न तु उत्तरपदस्य, परन्तु उत्तरपदस्य अवयवभूतः सः नुं न भवति। एवं खलु। अस्य व्याख्यानं पठनीयमस्ति। किं कथयति नपुंसकस्य झलजः इति नुं विधौ अङ्गस्य इति अनुवृत्तम्। अङ्गस्य इति अधिकारः षष्ठाध्यायस्य चतुर्थपादे अङ्गस्य इति अधिकारः आरभ्यते। एवं खलु। अतः नपुंसकस्य झलजः इत्यनेन नुं क्रियते किल। क्व नुमः उदाहरणं दृष्टमस्माभिः व्रीहि वा पाणि इत्यत्र।
तर्हि तद् अङ्गस्य उच्यते। कुतः अङ्गस्य इति अधिकारः वर्तते। अङ्गस्य विषये इतोपि काचित् व्यवस्था अस्माभिः पूर्वं श्रुता वर्तते। पदाङ्गाधिकारे तस्य च तदन्तस्य च इति। अङ्गादपि भवति, अपि च तदन्तात् अपि भवति। तदन्तात् अङ्गात् नाम अङ्गान्तादपि भवति इत्यर्थः। अस्तु, सः विषयः भिन्नः अथवा एतत् सम्बद्धः एव, परन्तु सद्यः अत्र बुद्धिं कुर्मः। नपुंसकस्य झलचः इति नुं विधौ अङ्गस्य इति अनुवृत्तं, नाम अङ्गस्य तत्र अनुवृत्तिः भवति। तथा च झलन्तस्य अजन्तस्य चाङ्गस्य क्लीबस्य नुं स्यात् सर्वनामस्थाने इत्यर्थः लभ्यते। कस्य? नपुंसकस्य झलचः, येन सूत्रेण अस्माभिः व्रीहिवापाणि इत्यत्र नुं कृतः, अथवा माषवापाणि इत्यपि भवितुम् अर्हति, व्रीहिवापाणि इत्यपि भवितुम् अर्हति उदाहरणम्। अस्तु, कथयति अग्रे। माषवापाणि इत्यत्र तु व्रीहिवापाणि इत्यपि स्वीकर्तुं शक्नुवन्ति उदाहरणं। सर्वनामस्थानं प्रति, सर्वनामस्थानसंज्ञकः प्रत्ययः कः? तत्र जसः स्थाने आगतः शि, तस्य शि सर्वनामस्थानम् इत्यनेन सर्वनामस्थानसंज्ञा क्रियते। अतः उच्यते माषवापाणि इत्यत्र तु सर्वनामस्थानं प्रति माषवापशब्दः अङ्गं भवति। एवं किल? माषवापशब्दः यः वर्तते तस्य अङ्गत्वं वर्तते। कुतः? यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेऽङ्गं, तस्य माषवापशब्दस्य विहितः नुमागमः तदवयवः एव भवति। अवगम्यते किल? नुमागमः यः वर्तते सः नुं तदवयवः एव अस्ति। कस्य? माषवाप इति शब्दस्य एव अवयवः वर्तते, न तु उत्तरपदभूतवापशब्दस्य एव अवयवः। अत्र बुद्धिः कर्तव्या। नाम एषः नुं यः विहितः सः केवल वापशब्दात् न विहितः अत्र, अथवा केवलस्य वापशब्दस्य नोक्तः एषः नुम्। एष नुं तु माषवाप इति शब्दस्य उक्तः, अतः माषवापशब्दस्य एव अवयवः भवति। नाम अङ्गं किं वर्तते अत्र? अङ्गं वर्तते अत्र माषवाप इति, तस्य नुम् उक्तः, स च नुं तद्भक्तः भवति, नाम तदवयवः भवति। कस्य? माषवाप इति शब्दस्य अवयवः भवति। अस्तु, तेन किं? तेन किमिति चेत् अग्रे कथ्यते। किं? तथा च उत्तरपदप्रातिपदिकान्तत्वाभावात्, नाम अस्य उत्तरपदभूतं यत् प्रातिपदिकान्तं वर्तते तत्र किं? वाप, तस्य एव अन्ते तद्वर्तते इति नास्ति। नाम उत्तरपदभूतप्रातिपदिकान्तत्वाभावात्, एवं किल? प्रातिपदिकान्त इत्यनेन, प्रातिपदिकान्त नुं विभक्तिषु इत्यनेन णत्वविकल्पस्य अप्राप्तौ नुं ग्रहणम्। एवं वा न वा? एवं किल? नाम प्रातिपदिकान्त नुं विभक्तिषु इत्यत्रापि केवलस्य प्रातिपदिकान्त इत्यस्य एव ग्रहणे सति अत्र णत्वं न प्राप्तं भवति। कुतः? तदेव खलु उच्यते उत्तरपदभूतप्रातिपदिकान्तत्वाभावात्। नाम अत्र उत्तरपदं यत् प्रातिपदिकम्, एवं किल? तस्य अवयवभूतः यः नकारः, अथवा तस्य अन्ते विद्यमानः यः नकारः, तस्य नकारस्य णत्वं भवति। यथा माषवापिणौ इत्यत्र अस्माभिः पठितमेव।
एवं किल। माषवापिणौ इत्यत्र यथा पठितं तद्वत् तत्र उत्तरपदं यद् वर्तते प्रातिपदिकं वापिन् तस्य अवयवभूतः वर्तते नकारः। माषवापाणि इत्यत्र तु तथा नास्ति। अत्र तु माषवाप अथवा तत्र उदाहरणे माष नाम अत्र स्वीकृते उदाहरणे प्रातिपदिकान्तस्य च स्वीकृते उदाहरणे माषशब्दः समानः अस्ति इति भ्रमं मा प्राप्नुवन्तु। अत्र भवन्तः व्रीहिशब्दमपि स्वीकर्तुं शक्नुवन्ति। माषवापिणौ इति एकः भिन्नः विषयः अस्ति, माषवापाणि इति एकः भिन्नः विषयः अस्ति। माषवाप इत्यत्र अकारान्तः शब्दः वर्तते, माषवापिणौ इत्यत्र माषवापिन् इति नकारान्तः शब्दः वर्तते इति बुद्धिं कुर्वन्तु। यद्यपि व्रीहि वाप इति शब्दं व्याख्याता स्वीकरोति स्म यदि, तर्हि इतोपि विषयः स्पष्टतायै भवति स्म, परन्तु भवतु, चिन्ता नास्ति। भवन्तः अत्र सूक्ष्मां बुद्धिं कृत्वा समन्वयनं कुर्वन्तु, स्पष्टता भविष्यति। एवं किल। पुनः पश्यन्तु। तस्य माषवापशब्दस्य विहितः नुमागमः तदवयवः एव भवति। कस्य अवयवः भवति? माषवाप इति समग्रस्य शब्दस्य अवयवः भवति। कुतः? यथा माषवापशब्दः अत्र अङ्गं वर्तते, माषवापशब्दात् अत्र नुं विहितः वर्तते, पदाङ्गाधिकारे तस्य च तदन्तस्य च। इत्यस्याः परिभाषायाः अत्र अपेक्षा अस्ति वा न वा तत्तु चिन्तनीयं, परन्तु माषवापशब्दात् अत्र माषवापशब्दस्य अत्र नुम् उक्तः वर्तते शीपरतः। केन? नपुंसकस्य झलचः इत्यनेन। अतः उक्तं माषवापशब्दस्य विहितः नुमागमः तदवयवः एव भवति, न तु उत्तरपदभूतवापशब्दस्य एव अवयवः। एवं खलु। केवलस्य उत्तरपदभूतवापशब्दस्य अवयवभूतः एषः न भवति। कः? नाम वाप इत्यस्य एव तत्र अवयवः भवति। कः? नुम् इति नास्ति। एवं किल। तेन किं? तेन तथा च उत्तरपदभूतप्रातिपदिकान्तत्वाभावात्, नाम प्रातिपदिकमित्यस्य कृते उत्तरपदमिति विशेषणं दत्तमिति खलु चर्चा आरब्धा वर्तते। अतएव गर्गभगिनी इत्यादीनि सिद्ध्यन्ति इति उक्तं वर्तते। अतः उच्यते नाम तथा च उत्तरपदभूतप्रातिपदिकान्तत्वाभावात्, नाम अत्र यः नकारः वर्तते अथवा नुं वर्तते सः केवलस्य उत्तरपदस्य वाप इत्यस्य अवयवः नास्ति, परन्तु समग्रस्य माषवाप इत्यस्य शब्दस्य अवयवभूतः वर्तते। अतः कथयति उत्तरपदभूतप्रातिपदिकान्तत्वाभावात् प्रातिपदिकान्त नाम सूत्रे विद्यमानेन प्रातिपदिकान्त इत्यनेन णत्वविकल्पस्य अप्राप्तौ नुङ्ग्रहणं, नाम तेन णत्वस्य विकल्पस्य अप्राप्तिः भवति। कुतः? अत्र प्रातिपदिकस्य नाम उत्तरपदभूतस्य प्रातिपदिकस्य अन्ते अत्र नुं नास्ति, परन्तु समग्रस्य माषवाप इति शब्दस्य अन्ते नुम् इति अस्ति। अतः प्रातिपदिकान्त इत्यनेन अत्र णत्वविकल्पः न प्राप्यते इत्यतः अत्र नुं ग्रहणं कृतं। समीचीनं। तर्हि अग्रे उच्यते। वस्तुतः मुख्यविचारः तु अधुना अस्ति। मुख्यविचारः अस्माभिः कः चिन्त्यमानः वर्तते? नाम प्रातिपदिकमित्यस्य कृते उत्तरपदमिति विशेषणं दातव्यम् इति यद् वार्तिकद्वारा उच्यमानं वर्तते तद् सूत्रकारस्यैव सम्मतं वर्तते। वार्तिकवचनं तु केवलं स्पष्टतार्थम् उक्तं, तत् सूत्रकारस्यैव सम्मतं वर्तते, तत्र नुं ग्रहणं कारणं भवति। अतः पश्यन्तु, प्रातिपदिकान्तत्वात् अत्र णत्वं न प्राप्तम्, अतः सूत्रे नुं ग्रहणं कृतम् इति उक्तं खलु। अग्रे पश्यन्तु। प्रातिपदिकस्य उत्तरपदत्वविशेषणाभावे तु, एवं खलु, यदि प्रातिपदिकस्य उत्तरपदत्वस्य विशेषणदानं तत्र न क्रियेत, माषवापशब्दान्त अवयवस्य, माषवाप इत्यस्मिन् इति शब्दस्य अन्तावयवः यः नुं वर्तते, तस्य नुमः माषवाप
इति प्रातिपदिकान्त अवयवत्वस्य नाम माषवाप् इति यत् इति प्रातिपदिकं वर्तते तत् प्रातिपदिकान्तावयवत्वस्य सत्वात् प्रातिपदिकान्त इत्येव सिद्धे नुङ्ग्रहणं व्यर्थं स्यात् इत्यर्थः न वा एवं किल माषवाप् इति सर्वस्य समग्रस्य प्रातिपदिकत्वं स्वीकृत्य प्रातिपदिकान्तावयवत्वस्य सत्वात् प्रातिपदिकान्तस्य तत्र विद्यमानत्वात् एषः नुं तस्यैव अङ्गभूतः वर्तते खलु अतः प्रातिपदिकान्त इत्यनेनैव तर्हि तु सिद्धिः भवति स्म कस्य अणत्वविकल्पस्य अतः नुं ग्रहणं व्यर्थं स्यात् व्यर्थं सत् नुं ग्रहणं किं ज्ञापयति यत् प्रातिपदिकम् इत्यस्य कृते उत्तरपदम् इति विशेषणं दातव्यम् नाम प्रातिपदिकं यद् उत्तरपदं तस्य अन्ते विद्यमानः यः नकारः तस्य एव तत्र णत्वं भवति माषवापिणो इत्यत्र यथा एवं किल अथ नुं ग्रहणस्य वैयर्थ्येन अयं सिद्धान्तः ज्ञायते इति उच्यते एवं खलु अग्रे कथयति तदेवं प्रातिपदिकस्य उत्तरपदत्वविशेषणे नुं ग्रहणं लिङ्गमिति स्थितं नाम तत्र नुं ग्रहणं तत्र लिङ्गं भवति इति एवं खलु प्रातिपदिकस्य नाम प्रातिपदिकान्त इत्यत्र यदुक्तं तत्र प्रातिपदिकान्त इत्यत्रापि प्रातिपदिकम् इति यदुक्तं तेन तत्र नाम तत् प्रातिपदिकं नूनमेव उत्तरपदभूतं भवेदेव इति एवं किल अत्र अस्ति सूक्ष्मस्य चिन्तनस्य अपेक्षा सकृत्पठनेन यदि न बुद्धौ प्रविष्टं पुनः पुनः पठनीयं स एव उपायः अस्ति परन्तु सर्वं स्पष्टम् ईषदपि तस्ततः नास्ति अस्तु एतावान् विचारः यदि सुष्ठु बुद्धौ प्रविष्टः तर्हि ततः अग्रे अपि अत्र कश्चन विशिष्टः विचारः उच्यमानः वर्तते अतः तदर्थं तत्र इदानीं वयम् अग्रे गच्छामः मन्ये एतावत्पर्यन्तं श्रुतः विषयः बुद्धिगतः जातः स्यादेव भवताम् अस्माकं वा अस्तु अग्रे इदानीं पुनः उच्यते किं वस्तुतस्तु नेदं लिङ्गम् इत्यतः नाम इदं लिङ्गं वस्तुतः न भवति इत्यतः तत्र पक्षान्तरं किमपि कथयति किमाह मूले पश्यन्तु किञ्च इति प्रहिण्वन् इत्यादौ हिवेर्नुमः णत्वार्थमपि नुं ग्रहणम् इति नाम यत्पूर्वं प्रयोजनम् उक्तं किं नाम अतएव नुं ग्रहणं कृतम् इति अङ्गस्य नुं विधानात् तद्भक्तो हि नुं न तूत्रपदस्य इति इत्यस्याः पङ्क्तेः यत् स्पष्टीकरणम् अस्माभिः अत्र कृतं एवं किल तत्र तस्मिन् विचारे यद्यपि तस्मिन् विचारे दार्ढ्यमेव वर्तते विचारान्तरं तु तत्र किञ्च इति कृत्वा उक्तवान् अस्ति इदानीं व्याख्याता तत्र यद् कथयन् अस्ति किं वस्तुतस्तु नेदं लिङ्गं तद् युज्यते वा न वा इति अथवा उभयमपि लिङ्गं भवति वा इति समग्रं पठित्वा अस्माभिः निर्णेतव्यं सद्यः व्याख्याता यथा कथयन् अस्ति अस्तु अङ्गीकुर्मः सद्यः एवं खलु यतः किञ्च इत्यनेन मूले किञ्च इति यदुक्तं खलु किञ्च इत्यनेन नाम अन्यदपि कारणं तत्र भवति तत्र नाम अन्यविधरीत्यापि वयं ज्ञातुं शक्नुमः यत् प्रकृते प्रातिपदिक इत्यस्य कृते तत्र
उत्तरपदत्वम् इति यद् विशेषणं दत्तं तद् अन्यविधरीत्या व्याख्यानं कृत्वापि स्पष्टीकर्तुं शक्यते। अतः तत्र अस्तु आरम्भः कृतः वर्तते, वस्तुतस्तु नेदन्लिङ्गम् इत्यतः किमाह किञ्च प्रहिण्वन् इत्यादौ हिवेः नुमः णत्वार्थमपि नुङ्ग्रहणम् इति। नुङ्ग्रहणस्य अन्यदपि किञ्चन प्रयोजनं वर्तते इत्यर्थः। तर्हि अन्यत्र यदि नुङ्ग्रहणस्य चारितार्थ्यं सञ्जातं तर्हि नुङ्ग्रहणम् अत्र उक्तस्य सिद्धान्तस्य कृते लिङ्गं न स्यात्। एतमेव विषयम् अभिप्रेत्य तत्र आरम्भं कृतवान् अस्य विचारस्य व्याख्याता किं वस्तुतस्तु नेदन्लिङ्गम् इति। एवं खलु। अतः अग्रिमां पङ्क्तिम् अवगत्य पुनः चिन्तनम् अत्र कर्तव्यं भवेत्। अस्तु पश्यामः किं कथयति अग्रे। किञ्चेति विशेषप्रदर्शने, नाम किञ्च इति यद् मूले उक्तं तत् द्वयोः अनयोः अव्यययोः प्रयोगः विशेषप्रदर्शनार्थे वर्तते। नाम अत्र विशेषः कश्चन वर्तते इति कथयति। हिवि प्रीणने इति धातुः भुवादिः भौवादिकः भुवादिगणे पठ्यते इति कथयति। इदित्वान्नुम् इदितो नुम् धातोः इत्यनेन नुम् भवति। स च मित्वात् तत्र मितिजोन्त्यात् इति परिभाषया हकारोत्तरवर्तीयः इकारः तस्मात् परतः आगत्य तिष्ठति। वकारोत्तरवर्ती इकारस्तु इत्संज्ञकः यस्य कारणेन एव नुम् अत्र आगतः। का स्थितिः? हिन्व इति स्थितिः। हि इत्यनन्तरं न इति तदनन्तरं व इति व्यञ्जनत्वं भजते। हिन्व इति। हिन्व इति धातोः लट् लकारः वर्तमाने लट् तस्य शत्रादेशः अर्थात् लटः शतृषा न चावक् प्रथमा समानाधिकरणे अनेन शत्रादेशः। एवं किल। का स्थितिः जायते? हिन् व अत् हिन्वत् इति किल। हिन्वत् इत्यस्मात् सुप्रत्ययः नुमागमः। हिन्वनत सोर्लोपः संयोगान्तस्य लोपः इत्यनेन तकारस्यापि लोपः। हिन्वनत एवं खलु। पठन् इत्यादीनि रूपाणि यथा सिद्ध्यन्ते अस्मिन् प्रयोगे द्विः नुम् भवति। एकः तु इदितो नुम् धातोः इत्यनेन तत्र धातोः नुम् अपरत्र च उइद्जां सर्वनामस्थाने इत्यनेन अपि तत्र उइदन्तत्वात् नुम् भवति। एवं किल। सूत्रं मया सम्यगेव स्मृतं वा अथवा दोषः आचरितः? उगिद्जां सर्वनामस्थाने अधातोः उगिताम् अङ्गानां धातुवर्जितानाम् अञ्चतेष्ट सर्वनामस्थाने परतः सर्वनामस्थाने परतः नुमागमः भवति इति। पचन् पचन्तो पचन्तः इत्यादीनि उदाह्रियन्ते। तेनैव नुमागमः। एवं किल। स च तद् हिन्व अत् हिन्वत् इति खलु शब्दः जातः आसीत्। तथा हिन्वत् इत्यत्र वकारोत्तरवर्तीयः अकारः तस्मात् परतः आगत्य तिष्ठति। हिन्वनत अग्रिमा प्रक्रिया उक्ता एव। सोर्लोपः संयोगान्तलोपः नाम तकारस्य लोपः भवति। हिन्वन् इति तत्र प्र इति पूर्वपदं स्वीक्रियते। अतः प्रहिन्वन् इत्यवस्थायां तत्र नुम् यः वर्तते प्रथमः यः नुम् इदितो नुम् धातोः इति यः वर्तते तस्य णत्वं केन? प्रातिपदिकान्तनुम् केन? तद् प्रातिपदिकान्तनुम् विभक्तिषु च इत्यनेन सूत्रेण। कुतः? यतः तत्र नुम् ग्रहणं कृतं।
पूर्वपदं वर्तते प्र, तत्र पूर्वपदस्थं निमित्तं च वर्तते रेफः, अतः पूर्वपदस्थान्निमित्तात् अस्य न इति वर्णस्य णत्वं भवति इत्यर्थः। एवं किल। हा, तर्हि अस्तु, रूपसिद्धिः कृता, परन्तु विचारः तु अग्रे। पङ्क्तिं पश्यन्तु इदानीम् एकवारं। किञ्च प्रहिण्वन् इत्यादौ विहेर्नुम हिवेर्नुमः णत्वार्थमपि नुं ग्रहणं, नाम प्रहिण्वन् इत्यत्र हिवधातोः यः नुं कृतः वर्तते तस्य अपि णकारः भवतु, एतदर्थमपि अत्र नुं ग्रहणं कृतं वर्तते इत्यर्थः। एवं खलु। इदानीं व्याख्यां प्रति आगच्छन्तु। किं कथयति? कथयति माषवापाणि इत्यत्र नुमः नस्य, माषवापाणि नाम पूर्वम्, इतः पूर्वं यः विचारः अस्माभिः कृतः इत्यत्र नुमः नस्य प्रातिपदिकान्तत्वे अपि प्रहिण्वन् शब्दे नुमः नस्य प्रातिपदिकान्तत्वाभावात् प्रातिपदिकान्त इत्यनेन णत्वविकल्पस्य अप्राप्तेः तदर्थं नुं ग्रहणम् आवश्यकम्। समीचीनं। यदि भवता एवम् उच्यते पूर्वपक्षिणा यद्भोः माषवापान् इ इत्यवस्थायां नैव माषवापान् इति समग्रस्य एव प्रातिपदिकस्य अन्तावयवः भवति एषः नुम्, अतः तेनैव सिद्धिः भवति इति कृत्वा नुं ग्रहणं व्यर्थं, तत्र व्यर्थं सत् तत्र उत्तरपदम् इत्यस्य प्रातिपदिकम् इत्यस्य कृते विशेषणं दातव्यम् इति यद् उच्यते, नाम इति न वक्तव्यं। कुतः? यतः नुं ग्रहणस्य तु अन्यत्रापि प्रयोजनम् अस्ति एव। प्रातिपदिकान्तत्वात् व्रीहिवापाणि इति व्रीहिवापाणि अथवा माषवापाणि इत्यादीनि रूपाणि सिद्धान् चेदपि तत्र प्रातिपदिकस्य अन्ते यत्र एषः नुं नास्ति तत्रापि णत्वं भवतु, एतदर्थं नुं ग्रहणं कर्तव्यं। तच्च स्थानम् अस्माभिः किं दृष्टं? प्रहिण्वन् इति शत्रन्तः प्रयोगः तत्र दृष्टः। यद्यपि एकः प्रकारः पूर्वं प्रतिपादितः वर्तते, तत्रापि बुद्धिं कुर्मः। नाम तत्र उत्तरपदभूतं यद् वापशब्दः वर्तते तस्य अवयवः नास्ति कः नुं, परन्तु समग्रस्यैव प्रातिपदिकस्य अवयवः वर्तते नुं। तथा चेत् प्रातिपदिकान्त इत्यनेनैव खलु सिद्ध्यति। एवं खलु। तर्हि नुं ग्रहणस्य किं प्रयोजनं? नुं ग्रहणं व्यर्थं खलु। तर्हि तत्र उच्यते व्यर्थं स ज्ञापयति, नाम अत्र प्रातिपदिकम् इत्यस्य उत्तरपदमिति विशेषणं दातव्यम्। उत्तरपदविशेषणे सति तु वाप् इति उत्तरपदस्य नुम् इति अङ्गभूतं न भवति, अपि तु माषवाप इत्यस्य अङ्गभूतं भवति। एवं खलु। अतः तत्र नुं ग्रहणं व्यर्थं भवति। व्यर्थं सत् तद् उक्तस्य सिद्धान्तस्य ज्ञापनं करोति, परन्तु इदानीं किम् उच्यमानं वर्तते? भोः, नुं ग्रहणं व्यर्थं नास्ति, तत्र तस्य प्रहिण्वन् इत्यादिषु प्रयोगेषु अस्ति चारितार्थ्यम् इत्युच्यते। एवं किल। अग्रे कथयति अतः उत्तरपदत्वस्य प्रातिपदिकविशेषणत्वे कथं नुं ग्रहणं लिङ्गं स्यात् न वा? तस्य अन्यत्र चारितार्थ्यम् अस्ति एव खलु। अन्यत्र यदि प्रयोगः एव न स्यात्, उपयोगः एव न स्यात् अस्य कस्य नुमः, तर्हि उत्तरपदस्य प्रातिपदिकविशेषणे कथं नुं ग्रहणं लिङ्गं भवति इति। अपि च उत्तरपदस्य प्रातिपदिकत्वेन विशेषणे सति अस्माभिः किं साध्यमानं वर्तते? किमर्थं वयम् अत्र प्रातिपदिकमिति उत्तरपदत्वेन अपि परिगणयन्तः स्मः? गर्गभगिनी इत्यादिषु णत्वं न स्यात्, एतदर्थं खलु परिगणयन्तः स्मः। तन्निमित्तं सर्वापि एषा चर्चा। एवं खलु। तर्हि कथयति तस्मात् उत्तरपदविशेषणे भाष्यमेव शरणमिति भावः। तर्हि कः उपायः आश्रयणीयः? भाष्यस्य सिद्धान्तः एव ग्राह्यः। भाष्यस्य सिद्धान्तः कः? इदं वार्तिकं। किम्?
उत्तरपदं यत्प्रातिपदिकं तदन्तस्यैव णत्वम् इति। समीचीनम्। अतः एतावन्तं विचारम् अत्र पश्यन्तु। अत्र इतोपि कश्चन विचारः वर्तते, एतत् सम्बद्धः एव विचारः कश्चन इतोपि वर्तते, तद्विषये वयम् अग्रे द्रक्ष्यामः। अद्यतनपाठस्तु तावत् अत्रैव उपसंह्रियते। एतावन्तं विचारं कृत्वा सिद्धाः भवामः अग्रिमपाठाय। यद्यपि तत्र गर्गभगिनी इत्यत्र णत्वं कुतः न भवति इति विचारस्तु समाप्तः, परन्तु अग्रे कश्चन विचारः एतत् सम्बद्धः करिष्यते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च प्रकरणस्य अस्य समासाश्रयविधिप्रकरणस्य तत्र 30 पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।